कयटेन व्याख्यायते नित्य शब्द पालिनाम मते राजपुरुषादीन वाक्य विषय पद स्वरूपावयवानी वाक्य विषय पद स्वरूपावयवानी तत्र स्वरूपावयवत्वमपि न बाष्टम्। अतः अग्रे उच्यते वर्णवत् अनर्थकोपलभ्यमानानि अर्थात वर्णेषु कथा अवयव भ्रमः तथा अत्रापि अवयव भ्रमः अवयवो नास्ति किन्तु अवयव भ्रमो विद्यते। तर्हि यदि अवयव भ्रमः तर्हि समर्थानां परिभिः इत्यादि सङ्गतं स्यात्। तत्र उच्यते वस्तुतः निरवयवान्येव माने राजपुरुषादीनि पदानि वाक्य विषय पद स्वरूपावयवानी वस्तुतः वर्णवत् अनर्थको अनर्थकोपलभ्यमाना वयवानी तत्त्वतः निरवयवान्येव यदि निरवयवान्येव तर्हि समर्थानां परिभिः सुबन्तेन सह सुबन्तस्य सुबन्तेन सुबन्तं समर्थवत् भवति स च समाससंज्ञं भवति इति उच्यते। तर्हि यदि निरवयवान्येव तैः समर्थः विधिः इत्यस्य का गतिः तर्हि उच्यते निरवयवान्येव केवलम् असत्यप्रक्रियाश्रयणेन अन्वाख्यायन्ते जहति पदानि स्वार्थं जस्य निर्वयवान्येव तैः यदि निर्वयवान्येव तर्हि समर्थ्य समर्थानां परिभिः इत्यस्य का गतिः तदा समाधत्ते केवलम् असत्यप्रक्रियाश्रयणेन अन्वाख्यायन्ते जहति पदानि स्वार्थं यस्यां सा इति तेन उच्यते। तयटेन भाष्यस्य व्याख्या कृता नागेशेन उच्यते पद स्वरूपावयवत्वमपि न वास्तवम्। यदि यद्यपि वाक्यं निर्वयमान्येव पदानि तर्हि तत्र केवल असत्यप्रक्रियाशयेन इत्यत्र नागेशेन उच्यते पद घटक वाक्यघटक पदसारूप्यात् तदर्थम् आरोप्य व्याख्यानं क्रियते। वस्तुतः तत्र पद वाक्यघटक पद सारूप्यात् तदर्थमपि अध्यारोप्य अन्वाख्यानं क्रियते इत्यस्य कोऽर्थः अर्थात् यदि वैयाकरणानां मते समासे खलु भिन्नैव शक्तिः पङ्कजशब्दो उच्यते अत्र उच्यते वाक्यघटकपदसारूप्यात् एव तदर्थम् आरोप्य व्याख्यायते निर्वचनं क्रियते तदर्थम् आरोप्य आरोपः कथं क्रियते यदि समासे खलु भिन्नैव शक्तिः विद्यते अखण्डं वाक्यं वाक्ये शक्तिः विद्यते नागेशवनिच्यते कि वाक्यघटकपदसारूप्यात् तदर्थम् आरोप्य अन्वाख्यानं क्रियते अन्वाख्यायते जहति पदानि स्वार्थं यस्याम् इति अन्वाख्यायते। तर्हि अग्रे उच्यते किमर्थं जहति पदानि स्वार्थं यस्याम् इत्यत्र पद नहि अर्थं स्वार्थम् अजहतः स्वार्थेन वशीभूतस्य पदस्य अर्थान्तरौ पादानं सङ्घटते परार्थाभिधानं वृत्तिः उच्यते परस्य शब्दस्य जो अर्थः तस्य विधानं तदा यदि स्वार्थेन वशीभूतः अर्थात् स्वार्थसम्पादने व्यग्रहशब्दः कथं
अर्थान्तरम अर्थान्तरस्य अर्थान्तरम बोधयेत्। अतः स्वार्थस्य त्यागे एव अर्थान्तरम बोधनम् स्यात्। यदि अर्थान् स्वार्थस्य त्यागः तर्हि सम्बन्धो नित्यः, तर्हि सत्तानां नित्यत्वम् अङ्गीकृतां प्रियकरणानां विकारस्य अयम् अवसरः विद्यते। तर्हि अत्र तु उच्यते पुनः यद्यपि भाष्यकालेणापि स्पष्टमुच्यते विजः सार्थायां वृत्तौ पुरुषमात्रस्य आनयनं प्राप्नोति इति, तथापि अग्रे भाष्यकालेन समर्थिता यः स्वार्थावृत्ति युक्तं पुनर् यः स्वार्थावृत्ति नाम युक्तं कथं युक्तम्।